सारस्वतमन्वन्तरे कृतत्रेताद्वापरकलिसंज्ञकानां चतुर्युगानां मध्ये वर्तमाने अष्टाविंशतितमे कलियुगे तत्प्रथमचरणे तथा 50 कोटियोजनविस्तीर्णभूमण्डलान्तर्गत सप्तद्वीपमध्यवर्तिने जम्बूद्वीपे तत्रापि श्रीसरयूगङ्गादिसरिद्भिः पूते परमपवित्रे भारतवर्षे आर्यावर्तान्तर्गत ब्रह्मावर्तैकदेशे पुण्यप्रदेशे उत्तमे उत्तरप्रदेशे अयोध्याजनपदे ब्रह्ममानसतीर्थसरयूनद्याः दक्षिणदिग्भागे श्रीरामकोटाख्ये क्षेत्रे जन्मस्थानेति तीर्थे श्रीकौसल्यानन्दवर्धनस्य लीलान्विते जन्मभूमौ श्रीमच्चक्रवर्ती दशरथमहाभागलालितस्य श्रीरामभद्रस्य विमलचरणसन्निधौ देवब्राह्मणभगवद्भक्तानां सन्निधौ श्रीमन्नृपतिवीरविक्रमादित्यसमयतः 80-द्विसहस्रसङ्ख्यापरिमिते कालयुक्तसिद्धार्थनामाख्यसंवत्सरे श्रीमार्तण्डे दक्षिणायने हेमन्तऋतौ मासानां मासोत्तमे मासे शुभे पौषमासे शुक्लपक्षे द्वादश्यां तिथौ बुधवासरे कृत्तिकानक्षत्रे साध्ययोगे भवकर्णे धनुराशिस्थिते श्रीसूर्ये वृषराशिस्थिते श्रीचन्द्रे मिथुनराशिस्थिते श्रीदेवराजगुरौ शेषेषु ग्रहेषु यथा यथा राशिस्थानस्थितेषु सत्सु एवं ग्रहगुणविशिष्टेऽस्मिन् शुभक्षणे गोत्रोच्चारः नामोच्चारः अखिलभारतीयानां नानागोत्रधारकाणां श्रीरामभक्तानां प्रतिनिधिभूतोऽहं विश्वशान्तिसामञ्जस्य स्थापनार्थं सकलाधिव्याधिनिवारणार्थं तत्तत्समयानुगतनानाविध अनिष्टारिष्टनिवृत्तये सस्यश्यामलेते विख्याते अस्मिन् भारते अरण्यरक्षणार्थम् अभिवृद्ध्यर्थं च समग्र भारते सुवर्षणद्वारा अन्तर्जलपरिमाणस्य अभिवृद्ध्यर्थं समग्रस्य कृषिक्षेत्रस्य अभिवृद्ध्या धान्यादीनाम् अभिवृद्ध्यर्थं सर्वेषां जीवजन्तूनाम् अगत्यजीवजलप्राप्त्यर्थं नवदेहल्यां वर्तमानस्य केन्द्रसर्वकारस्य आधिक्येन कार्यक्षमतावृद्ध्यर्थं सर्वेषु राज्येषु सर्वकारस्य तथा अधिकारिणां लोकहितराष्ट्रहितकार्यकारित्वाभिवृद्ध्यर्थं शत्रुदेशानां पीडायाः अपनोदनार्थम् आन्तरिकानां बाह्यानां च भयोत्पादकानां निवारणार्थम् अयोध्यायां श्रीरामचन्द्रस्य भव्यमन्दिरनिर्माणपूर्वक आर्यसंस्कृतोत्थानाय अयोध्यायाः कृतविश्वसांस्कृतिकराजधानी संकल्पस्य सिद्धये काशीमथुरादितीर्थक्षेत्रेषु भव्यमन्दिरनिर्माणपूर्वकं मूलस्थाने एव विग्रहप्रतिष्ठापनार्थं सम्पूर्णदेशे गोहत्या प्रतिबन्धनपूर्वक गोरक्षा गोसंवर्धनार्थं देशे सर्वविधस्य